ओम गं गणपतये नमः। श्री शनैश्वर कृत श्री नृसिंहस्तुतिः। श्री गुरुभ्यो नमः। हरिः ओम। सुलभो भक्तियुक्तानां दुर्दर्शो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुभक्ते वत्सलः प्रणम्य साष्टाङ्गमशेषलोककिरीटनिराजितपादपद्मम् श्रीशनिर्वाच यत्पादपङ्कजरजः परमादरेण संसेवितं सकलकल्मषराशिनाशम् कल्याणकारकमशेषनिजानुगानं तत्त्वं नृसिंहमहिदेहि कृपावलोकम्। सर्वत्र चञ्चलतया स्थिता यापि लक्ष्म्या ब्रह्मादिवन्द्यं पदया चिरयान्यसेवी पादारविन्दं युगलं परमादरेण तत्त्वं नृसिंहमहिदेहि कृपावलोकम्। यद्रोपमागमशिरप्रतिमाद्यमाध्य आध्यात्मिकादिपरितापहरं विचिन्त्यं योगीश्वरैरपगताखिलदोषसङ्गैः तत्त्वं नृसिंहमहिदेहि कृपावलोकम्। प्रह्लादभक्तवचसा हरिराविरासा स्तम्भे हिरण्यकश्पुं य उदारभावः पूर्वो निर्दाय तद् उदरो नखरिददार तत्त्वं नृसिंहमहिदेहि कृपावलोकम्। यो नैजभक्तमलाम्बुदीभूतरोग्र शृङ्गप्रपात विशदन्ति सरीसृपेभ्यः सर्वात्मकः परमकारुणिको ररक्ष तत्त्वं नृसिंहमहिदेहि कृपावलोकम्। यन्निर्विकारपररूपविचिन्तनेन योगीश्वरा विषयवीतसमस्तरागाः विश्रान्तिमाप्विरविनाशवन्तीं पराख्यां तत्त्वं नृसिंहमहिदेहि कृपावलोकम्। यद्रोपमुग्रपरिमर्दनभावशाली सचिन्तनेन शकलाघविनाशकारी भूतज्वरग्रहसमुद्भवभीतिनाशं तत्त्वं नृसिंहमहिदेहि कृपावलोकम्। यस्योत्तमं यश उमापति पद्मजन्म शक्रादि दैवता सभासु समस्तगीतं शक्तैव सर्वश्रमलप्रशमैकदक्षं सत्त्वं नृसिंहमहिदेहि कृपावलोकम्। इत्थं श्रुत्वा स्तुतिं देवः शयनिकल्पितां हरिः उवाच ब्रह्मउन्दस्थं शनिं तं भक्तवत्सलः। श्रीनृसिंह उवाच प्रसन्नोऽहं शने तुभ्यं वरं वरया शोभनं यं वाञ्छसि तमेव त्वं सर्वलोकहितावहम्। श्रीशनिर्वाच नृसिंहत्वं मयि कृपां कुरु देवदयानिधे मध्वासरस्तव प्रीतिकरस्याद् देवतापते मत्कृतं तत्परं स्तोत्रं शृण्वन्ति च पठन्ति च सर्वान् कामान् पूरयेतास्तेषां त्वं लोकभावना। श्रीनृसिंह उवाच तथैवास्तु शनेऽहं वै रक्षो भुवनसंस्थितः भक्ता कामान् पूरयिष्येत् त्वं ममैकवचः शृणु तत्कृतं मत्परं स्तोत्रं यः पठे शृणुयाच्चयः द्वादशाष्टमजन्मस्तात् त्वद्भयं मास्तु तथैवै। शनिर्नरं देवं तथेति प्रत्युवाचः ततः परमसन्तुष्टाः जयेति मनयो वदन्। श्रीकृष्ण उवाच इत्थं शनेश्वरस्य नृसिंहदेवसंवादमतेत् स्थवनं च मानवः शृणोति यः श्रावयते च भक्त्या सर्वाण्यभीष्टानि च विन्दते ध्रुवम्। इति श्रीभविष्योत्करपुराणे रक्षोभुवनमाहात्म्ये श्रीशनैश्वरकृत श्रीनृसिंहस्तुतिसम्पूर्णं शनीश्वरान्तर्गत श्रीमुख्यप्राणान्तर्गत श्रीलक्ष्मीनरसिंहप्रियतां स्फीतो भवतु। श्रीकृष्णार्पणमस्तु।